नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। अद्य उत्तरायणकाल शुभारम्भः। उत्तरप्रदेशेषु महाकुम्भमेलायाः प्रोज्वलप्रारम्भः। पी.वी. अन्वर् केरलविधानसभाङ्गत्वं परित्यक्तवान्। सूपर् कप् पादपादुक अन्तिमक्रीडायां बार्सिलोनिया किरीटं सम्पादितवान्। वार्ताः सविस्तरम्। ज्योतिषशास्त्रे आदित्यः मकरमासस्य प्रथमे दिने अद्य जनवरी मासस्य 14तमे दिने उत्तरायणे प्रविष्टवान्। मकरमासादारभ्य मिथुनमासपर्यन्तं षण्मासानि एव उत्तरायणकालमिति कथ्यते। आत्मप्रभावकार्यस्य आदित्यस्य प्रताप शौर्यादि सात्विकगुणाः एतन्मासेषु द्रष्टुं शक्यते। शिशिर वसन्त वर्षादयः प्रधान ऋतवः मासेषु अस्मिन् सम्भवन्ति च। उत्तरप्रदेशेषु प्रयागराज देशे महाकुम्भमेलायाः समारम्भः प्रारभत। कोटिशः भक्तजनाः गंगा यमुना सरस्वत्याः संगमस्थानमिति विख्याते त्रिवेण्यां प्रतिकूल कालावस्थाम् अतिशैत्यं च विगणय्य जय श्रीराम हर हर शंभो जय गंगामत्या इत्यादिभिः मुखरिते भक्तिसान्द्रे अंतरिक्षे स्नानं कृत्वा भक्त्याः परमकोटिं प्राप्नुवन्ति। आध्यात्मिक पैतृकस्य विश्वासस्य च संगमस्थानं भवति महाकुम्भमेलेति प्रधानसचिवः श्री नरेन्द्र मोदीजी स्वस्य भाषणे उद्घोषितवान्। केरलराज्यविधानसभासामाजिकः श्री पी.वी. अन्वर् स्वस्य पदवीतः त्यागपत्रम् अदात्। द्विवारं महाशयोऽयं निलम्बूर् मण्डलात् सामाजिकत्वं प्रतिनिधीकरोति स्म। पूर्वं स्वयं LDF संघटनायाः भागभागी आसीत्। श्वः एतत् बन्धं परित्यज्य पश्चिमबङ्गाल् देशेषु ममता बानर्जी महोदयायाः तृणमूल कांग्रेस् संघटनायाः अङ्गत्वं स्वीकृतवान् च। भाविकाले सः केरलेषु UDF संघटनायाः भागभाजं करिष्यति इति मन्ये। सौदी अरेबिया राष्ट्रेषु सम्पद्यमानायां स्पानिश सूपर् कप् अन्तिम पादपादुक क्रीडायां बार्सिलोनिया टीम् मौलिं सम्पादितवान्। धन्यवादः।